ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा मन्नाथ श्रीजगन्नाथो मद्गुरुः श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ॐ शान्ति शान्तिः। अयम् अस्माकं तृतीयः पाठः अस्ति। सर्वेभ्यः स्वागतं, सादरं नमस्काराः अपि। तर्हि एतावत्पर्यन्तम् अस्माकं पाठद्वयम् अभवत्। प्रथमे पाठे तु शुभारम्भः कृतः, पुनश्च द्वितीये पाठे सुभाषितानां पठनं, पुनश्च केषाञ्चन शब्दानाम् अभ्यासः अपि कृतः। तर्हि शब्दानाम् अभ्यासम् अस्मिन् पाठे पुनः वयम् अनुवर्तयामः। अस्तु, तर्हि आदौ वयं किं कुर्मः इत्युक्ते पुनरेकवारं सुभाषितानां वाचनं कुर्मः। तत् किमर्थम् कारयामि इत्युक्ते अस्माकम् उच्चारणस्य स्पष्टता भवतु इति। तदर्थमेव अहं वदामि यत् पुनरेकवारम् अग्रे अपि केषुचित् पाठेषु वयं सूक्तीनाम् अथवा सुभाषितानाम् अभ्यासम् अवश्यं करिष्यामः। अधुना अहं मम फलकं दर्शयामि। तर्हि अद्य प्रतिभा भगिनी, सीमा भगिनी, मेघना भगिनी, राधिका, सत्यप्रेमा, शरत् महोदयः, प्रतिभा प्रसाद। प्रतिभा भगिनी द्विवारं भवती प्रविष्टवती वा अत्र? अहं न श्रोतुं शक्यते, एकवारं वदति वा? अत्र प्रतिभा प्रसाद इति द्विवारं नाम अस्ति। अहं गणकयन्त्रे प्रयत्नं कृतवती, तत्र न श्रोतुं शक्यते, अतः दूरवाण्यां प्रयत्नं कृतवती, इदानीं प्राप्तम्। अस्तु, तर्हि तत्र द्विवारं प्रवेशः दृष्टः, अतः मम भ्रमः जातः। अस्तु, चिन्ता नास्ति। अहम् अधुना स्क्रीन् शेर् करोमि, विंडो इति करोमि। तर्हि प्रथमः अवसरः भवतु प्रतिभा भगिन्याः एव। भवती द्रष्टुं शक्नोति किल अत्र सुभाषितानि? आं महोदय। तर्हि सुभाषितानि वक्तव्यानि। अन्ये सर्वे म्यूट् मध्ये तिष्ठन्तु। प्रतिभा भगिनी दूरवाण्यां पश्यति आसम्। इदानीं स्पष्टं दृश्यते। अस्तु अस्तु, वदतु भगिनी सुभाषितानि। प्रथमं वदामि वा? प्रथमं सुभाषितम्। अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। अत्र अद्य अहमेकं नूतनं विषयं वदामि। तत्र भवन्तः अत्र पश्यन्तु, यदा विसर्गः अस्ति, यदा अत्र विसर्गः दृश्यते वा? निजः तदनन्तरं परः इति। अत्र विसर्गः दृश्यते वा? निजः। यदि विसर्गः अस्ति तदनन्तरं यदि पकारः अस्ति चेत् तर्हि मध्ये आङ्ग्लभाषया एफ् इति यत् वदामः तदा तद्वत् उच्चारणं कर्तव्यम्। अहम् एकवारं वदामि।
अयं निजः परो वेति, अयं निजः परो वेति इति विसर्गस्य तत्र उच्चारणं कर्तव्यं। स्पष्टं वा प्रतिभा भगिनी? आं महोदय। अस्तु। पुनरेकवारम्। अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। द्वितीयमपि उद्यमेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। इदानीं सीमा भगिनी तृतीयस्य दृश्यते वा? तृतीय सीमा भगिनी। तृतीयं सुभाषितानि न कश्चित् तृतीयं सुभाषितम् एकवचनं। सुभाषितं न कश्चित् जानाति श्वः भविष्यति अतः श्वः करणीयानि कुर्यात् दैवो बुद्धिमानः। पुनरेकवारं भगिनी। तृतीयं सुभाषितं न कश्चित् अपि जानाति किं कस्य श्वो भविष्यति अतः श्वः करणीयानि कुर्यात् दैव बुद्धिमान्। अत्र अहं किञ्चित् लिखित्वा दर्शयामि कथं वक्तव्यम् इति। एकनिमिषम्। अत्र किमर्थं स्पष्टं किञ्चित् तर्हि अत्र किम् अस्ति? अतः इति अस्ति, ततः अग्रे श्वः इति अस्ति। आं किल? अतः इति श्वः इति अस्ति, पुनः श्वः इति अस्ति, करणीयानि इति अस्ति। तर्हि अत्र विसर्गस्य उच्चारणं कथं कर्तव्यम् इत्युक्ते एवं कर्तव्यम्। अतः श्वः उच्चारणसमये अतः श्वः इति कर्तव्यम्। अत्र कथं कर्तव्यं? श्वः इति अस्ति किल? अत्र आङ्ग्लभाषाया लिखयामि AHK अक् श्वः करणीयानि, श्वः करणीयानि। इदानीम् अहम् एकवारं द्वितीयं पादं, केवलं द्वितीयं पादम् उच्चैः वदामि। अतः श्वः करणीयानि, अतः श्वः करणीयानि। एकवारं वदतु भगिनी। आम्। तृतीय सुभाषितं न कश्चित् अपि जानाति किं कस्य श्वो भविष्यति अतः श्वः करणीयानि कुर्यात् दैव बुद्धिमान्। विसर्गस्य परः, in the front of visargah, if there is pakarah then f sound, if there is pakarah then f sound. विसर्गस्य परः यदि सकारः अस्ति अथवा शकारः अस्ति चेत् तर्हि विसर्गस्य स्थाने सकारः अथवा शकारः एव वक्तव्यः। ओके। अत्र किं भवति? अतः श्वः करणीयानि, अतः श्वः करणीयानि। पुनश्च साधु अत्र किम् अस्ति? कुर्याद् दैव। सो कुर्यादद्यैव, कुर्यादद्यैव एवं भवतु उच्चारणं। अहं लिखामि इतोपि एकवारं। कुर्यादद्यैव एवं। क्षम्यतां, कुर्याद् इति। कुर्यादद्यैव, कुर्यादद्यैव, यै दद्यैव, दद्यैव। पुनरेकवारं। कुर्यादद्यैव अथवा कुर्यादद्यैव, कुर्यादद्यैव। साधु। इदानीं सम्पूर्णं सुभाषितं वदामि। तृतीयं सुभाषितं न कश्चित् अपि जानाति किं कस्य श्वो भविष्यति अतः श्वः करणीयानि
कुर्याद् कुर्यादैव बुद्धिमान् याद् अद्यैव और कुर्यादद्यैव बुद्धिमान् कुर्याद् अद्यैव बुद्धिमान् अग्रिमम् चतुर्थं सुभाषितम् हृदयं हृदयं यस्य भाषितं सत्यभूषितं कायाः परहिते यस्य कलिस्तस्य करोति किम् अत्र किम् अस्ति विसर्गस्य परतः कायः परहिते तर्हि तत्र कः शब्दः कः ध्वनिः श्रावणीयः एफ् सौण्ड् कायः कायः परहिते परहिते कायः परहिते अहं वदामि पुनरेकवारं चतुर्थं सुभाषितं हृदयं हृदयं यस्य भाषितं सत्यभूषितं कायाः परहिते कायाः न कायः परहिते कायः परहिते यस्य कलिस्तस्य करोति किम् साधु कायः परहिते कायः परहिते यस्य कालिस्तस्य करोति किम् कालिन कलिस्तस्य करोति किम् कलिस्तस्य करोति किम् अत्र कलिः नाम कलियुगः यस्य हृदयं दयापूर्णम् अस्ति यस्य भाषणं भाषितं सत्यभूषितम् अर्थात् यः केवलं सत्यवचनानि वदति यः सर्वदा स्वदेहं कायः देहः शरीरं पर्यायपदानि समानार्थकानि पदानि यः स्वस्य देहं सर्वदा परहिते करोति इत्युक्ते परस्य हितं परोपकारं स्वदेहेन परोपकारम् एव करोति तस्य कलिः किमपि न कर्तुं शक्नोति इत्युक्ते तस्य उपरि कलेः प्रभावः न पतति इति अर्थः वयं वदामः किल कलिकाले सर्वे दुष्टाः भवन्ति इति किमर्थं कलिप्रभावः समयप्रभावः कलियुगस्य प्रभावः वातावरणं तथा अस्ति किन्तु यस्य हृदयं दयापूर्णं भाषणं सत्ययुक्तं सर्वदा परोपकारी अस्ति तस्य कलिः बाधां न करोति इति अस्य सुभाषितस्य अर्थः अस्तु अग्रे मेघना भगिनी महोदय पंचम सुभाषितम् नपुंसकलिङ्गे किं भवति पंचमं सुभाषितम् साधु आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं सब्रह्मचारिभ्यः पादं कालक्रमेण च अत्र किम् अस्ति इदानीम् एतानि सुभाषितानि अनुष्टुप् छन्दसि रचितानि सन्ति कस्मिन् छन्दसि अनुष्टुप् अनुष्टुप् इति छन्दसः नाम छन्दस् इत्युक्ते मीटर् इति किमपि वदन्ति आङ्ग्लभाषया अत्र छन्दसः नाम अस्ति अनुष्टुप् अनुष्टुप् छन्दसि प्रतिपादम् 8 अक्षराणि भवन्ति अनुष्टुप् छन्दसि प्रतिपादम् 8 अक्षराणि भवन्ति क्षम्यताम् अत्र अधिकः ध्वनिः श्रूयते तर्हि अत्र द्वितीयं चरणम् एकवारं पश्यामः गणनां कुर्मः पादम् अत्र अक्षरद्वयं पादं पुनश्च स ब्रह्म ह चा रि भ्यः इति अत्र 6 6 + 2 किं भवति 6 + 2 =
अष्टम भवति सो पादम इति द्वयं स उच्चारणस्य गणना कर्तव्या न तु लिखितस्य अक्षरस्य उच्चारणस्य पादम इति द्वयं स ब्रह्म फ चा रि भ्यः इति षड् तर्हि योजयामश्चेत् द्वयं षड् मिलित्वा अष्ट अतः तत्र अवसानं शक्यते अवसानं नाम ब्रेक सो उच्चारणे पादं स ब्रह्मचारिभ्यः अत्र एफ साउंड न आवश्यकं यतोहि तत्र वयं अवसानं कुर्मः ब्रेक स्वीकुर्मः यदि वयं ब्रेक न इच्छामः यदि वयं ब्रेक न इच्छामः अवसानं न इच्छामः तदा एफ साउंड कर्तव्यः अतः प्रकारद्वयमपि साधु एव पादं स ब्रह्मचारिभ्यः ब्रेक पादं कालक्रमेण च इति एकः प्रकारः द्वितीयं प्रकारमपि श्रावयामि पादं स ब्रह्मचारिभ्यः पादं कालक्रमेण च अवसानं विना संपूर्णस्य पादस्य अथवा चरणस्य उच्चारणम् एकेन श्वासेन क्रियते तत्तु द्वितीयः प्रकारकः अस्ति अस्तु साधु अग्रे छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयं मातपे फलन्यपि परार्थाय वृक्षाः सत्पुरुषाः इव दोषः अत्र जातः तर्हि परिष्करणीयः पुनरेकवारं प्रयत्नं करोतु स्थानद्वये दोषः छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयं मातपे फलन्य अपि परार्थाय वृक्षाः सत्पुरुषाः इव तत्र फलान्यपि आकारः अस्ति फलानि तत्र बहुवचनं रूपं प्रथमा विभक्तिः बहुवचनं फलं फले फलानि फलान्यपि परार्थाय वृक्षा सत्पुरुषा इव सत्पुरुषा इव यदा विसर्गस्य परतः स्वरः अस्ति चेत् अत्र इकारः स्वरः किल इकारः स्वरः विसर्गस्य परतः यदि स्वरः अस्ति तदा विसर्गस्य लोपः इत्युक्ते अदर्शनं तस्य उच्चारणं न कर्तव्यं सत्पुरुषा इव अस्तु पुनरेकवारं सम्पूर्णं सुभाषितं छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयं मातपे फलान्यपि परार्थाय वृक्षाः सत्पुरुषा इव साधु अग्रे अधुना सत्यप्रेमा भगिनी सत्यप्रेमा भगिनी अस्ति वा भगिनी भवती अधुना अग्रिमं सुभाषितं त्यजद्देवं तदेव सुभाषितं सप्तमं सोपानं सप्तमं सुभाषितं सप्तमं सुभाषितं क्षम्यतां त्यजद्देगं कुलस्यार्थं ग्रामस्यार्थं कुलं त्यजेत् पुनः तत्र कुलस्यार्थे ग्रामस्यार्थे तत्र अनुस्वारः नास्ति पुनः कुलस्यार्थे त्यजद् अत्र प्रथमपदतः त्यजेदेकं कुलस्यार्थे ग्रामस्यार्थे कुलं त्यजेत् साधु
ग्रामं जनपदस्यार्थे आत्मार्थे पृथ्वीं त्यजेत् पृथिवीं त्यजेत् पृथ्वी त्यजेत् साधु अग्रिमम् अग्रिमम् अष्टमसोपगम् अष्टमं सुभाषितम् सम्यक् उच्चारणं मन्दं मन्दं शीघ्रता नास्ति किन्तु शुद्धम् उच्चारणं भवतु अष्टमं सुभाषितम् उपकारीषु यः साधुः साधुत्वे तस्य को गुणः उपकारीषु यः साधुः स साधुरीति कीर्तितः तत्र सम्यक् न दृश्यते कीर्तितः उपकारीषु यः साधुः साधुत्वे तस्य को गुणः अपकारीषु यः साधुः स साधुरीतिः कीर्तितः तत्र प्रथमे पादे उपकारिषु द्वितीये पादे अपकारिषु उपकारी अपकारी कः उपकारी यः उपकारं करोति यः हेल्प करोति सः उपकारी यः हर्ट करोति हेल्प न करोति सः अपकारी अत्र साधुरिति अस्ति तत्र सन्धि विभाजनं कथम् इति दर्शयामि साधुः प्लस इति तद्भवति साधुरिति साधुः प्लस इति साधुरिति साधुरिति कीर्तितः साधुरिति कीर्तितः पुनरेकवारं भगिनी अष्टमं सुभाषितम् उपकारीषु यः साधुः साधुत्वे तस्य को गुणः अपकारीषु यः साधुः स साधुरिति कीर्तितः अस्तु अग्रे राधिका भगिनी मम सुभाषितं न किंचित सहसा कार्यं कार्यविदा क्वचित् क्रियते चेत् विविश्चैव तस्य श्रेयकरस्थितम् अत्र ब्रेक कुत्र भवतु इत्युक्ते अत्र ब्रेक भवतु अत्र अष्टाक्षराणि तदग्रे अष्टाक्षराणि अतः अत्र ब्रेक कर्तव्यः एवम् अष्टाक्षराणि पुनरेकवारं न किंचित् सहसा कार्यं कार्यविदा क्वचित् क्रियते चेत् विविश्चैव तस्य श्रेयकरस्थितम् अत्र अहं पदद्वयं लिखितवान् पदद्वयस्य उच्चारणं करोतु भगिनी अत्र प्रथमं किम् अत्र न किंचित् सहसा भगिनी अत्र अहं दर्शयामि पदद्वयम् अहं लिखितवान् किल अत्र रक्तवर्णेन उच्चारणं करोतु न द्वितीयं न अत्र सुभाषिते न इति अस्ति न किंचित् इति नास्ति न किंचित् इति वक्तव्यं न किंचित् इति न किंचित् सहसा कार्यं न किंचित् सहसा कार्यं कार्यविदा क्वचित् क्रियते चेत् विविश्चैव
तस्य श्रेयकरस्थितम्। अग्रे दशमं सुभाषितं वयमिह परितुष्टा वल्कलैस्त्वं दुकुलैः दुकूलैः सम इह। एकनिमिषं तत्र सम्यक् न दृश्यते, तत्र किं चेञ्ज् कर्तव्यमिति। अस्तु, वदतु भगिनि। वयमिह परितुष्टा वल्कलैस्त्वं दुकूलैः सम इह परितोषे निर्विशेषः सा तु भवति दरिद्रो यस्य तृष्णा विशाला मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः। धन्यवादाः भगिनि। इदानीम् अहं सर्वेषां संख्यां लिखामि इत्युक्ते अत्र उच्चारणस्य विषये यान् उपायान् अहम् अद्य उक्तवान् तदहं नोट्स् रूपेण भवतां सर्वेषां कृते प्रेषयामि। तत्र भवन्तः सम्यक् एकवारं पश्यन्तु, पठन्तु च। कदा एफ् सौण्ड् कर्तव्यः, कदा AHK अह् इति सौण्ड् कर्तव्यः, कुत्र अवसानं भवतु, तस्मिन् विषये अहं टिप्पणीं लिखित्वा अहं प्रेषयिष्यामि। अस्तु, इदानीम् अत्र नूतनं मया लेखनीयं। किं लेखनीयम् इत्युक्ते नाम पुनश्च 21 सेप्टेम्बर् इति। अत्र सर्वेषां नाम लिखामि। प्रतिभा इति, तदनन्तरं मेघना, सत्यप्रेमा, शरत्, राधिका, सीमा, अन्ये के आगतवन्तः एकवारं पश्यामि। अपर्णा। इदानीं भवन्तः वदन्तु, तत् प्लेलिस्ट् अहं प्रेषितवान् किल 120 वीडियोस्, तत्र कति दृश्यानि वीडियोस् भवन्तः अपश्यन्? प्रतिभा भगिनी, प्लेलिस्ट् मध्ये कति वीडियोस् भवती दृष्टवती? प्रतिभा भगिनी। महोदय अहं एकमेव दृष्टवती, पूर्णं न अभवत् महोदय, अहं करोमि। अस्तु अस्तु, चिन्ता नास्ति। प्रतिपाठम् अहम् एवं गणनां करोमि। मेघना भगिनी? दृश्यानि चत्वारि इति नपुंसकलिङ्गं। 4 दृश्यानि, 4 वीडियोस्, 4 दृश्यानि, साधु 4। सत्यप्रेमा भगिनी? 12 वीडियो दृश्यामि। 12। मन्दं मन्दं पश्यन्तु, श्रवणस्य संस्कारः भवति। शरत् महोदय? अहं 4 अस्तु, राधिका भगिनी? किं भगिनी? 9। शक्नोमि। भगिनी? 9 वा? अस्तु। सीमा भगिनी? 2 दृश्यामि। अस्तु। अपर्णा भगिनी? 2। अस्तु। साई कृष्णः? 2 एव वा? 2। अस्तु, तर्हि अत्र कति जनाः सन्ति? अत्र 1 2 3 4 5 6 7 8। तर्हि साई
साई प्रसादः पुनश्च अंकितः तेषां तत्र लेखनीयम् अनन्तरम् प्रति सप्ताहम् अहम् एवं प्रश्नं करोमि तस्य गणनां कुर्मः पुनः अधिकानि द्रष्टव्यानि इति नास्ति तस्य दृष्टस्य एव पुनरेकवारं दर्शनमपि प्रयोजनाय एव पुनः पुनः दर्शनमपि प्रयोजनाय एव भवति पुनः पुनः दर्शनेनापि प्रयोजनाय एव भवति अस्तु इदानीं शब्दानां प्रति गच्छामः तत्र मया अत्र किञ्चित् दर्शनीयं तर्हि तत्र कस्य प्रथमः अवकाशः यथा अहं गणे लिखितवान् प्रथमस्य अवकाशः अस्ति सत्यप्रेम भगिन्याः यतोहि गतपाठे भगिन्याः अवकाशः न आगतः आसीत् अतः आदौ सत्यप्रेम भगिनी भवती वाचयतु कः शब्दः कः शब्दः सत्यप्रेम भगिनी म्यूट मध्ये भवति म्यूट मध्ये अस्ति सत्यप्रेम भगिनी कनेक्शन प्रॉब्लम अस्ति का उक्त का वदामि महोदय कः शब्दः भवत्या अभ्यासः कर्तव्यः आसीत् कस्य शब्दस्य अभ्यासः कर्तव्यः आसीत् गुणीन् शब्दस्य एव गुणीन् शब्दः वा सत्यप्रेमा भगिनी अत्र लिखितं किल आत्मन् शब्दः इति न गुणीन् शब्दः महोदय सत्यप्रेम गुणीन् अस्ति महोदय अत्र पश्यतु गुणि महाशब्द गुणीन् इति राधिका भगिन्याः अत्र गणे अहं दर्शयामि किल सत्यप्रेमा भगिनी आत्मन् शब्दः पुल्लिङ्ग तर्हि भवती गुणीन् शब्दस्य अभ्यासं कृतवती वा अस्तु सत्यप्रेमा भगिनी गुणीन् शब्दमेव वदतु चिन्ता नास्ति गुणी गुणिनौ गुणिनः ये गुणीन् ये गुणिनौ ये गुणिनः गुणिनं गुणिनौ गुणिनः गुणिना गुणिभ्यां गुणिभिः गुणिने गुणिभ्यां गुणिभ्यः गुणिना गुणिभ्यां गुणिभ्यः गुणिनः गुणिनो गुणिनां गुणिनिः गुणिनोः गुणिषु अत्र केचन उच्चारणदोषाः गुणिनि इत्यत्र विसर्गः नास्ति गुणिनि इत्येव अत्र गुणिनोः इति विसर्गः श्रावणीयः पुनरेकवारं पंचमी षष्ठी सप्तमी पुनरेकवारं पंचमी षष्ठी सप्तमी पंचमी गुणिनः गुणिभ्यां गुणिभ्यः गुणिनः गुणिनोः गुणिनां गुणिनि गुणिनोः गुणिषु साधु इदानीं वाक्यानि वक्तव्यानि पञ्चवाक्यानि गुणी गुरुं पूजयति देवः गुणिभिः निमिषम् अहं किं करोमि इत्युक्ते वाक्यानि अहम् अत्र लिखामि तदा भवतां सर्वेषाम् अभ्यासः भवति वाक्यानि अहम् एकत्र लिखामि किं प्रथमं वाक्यं गुणी गुरुं पूजयति गुरुं पूजयति उत्तमं वाक्यम् अग्रे देवः गुणिभिः प्रसीदति देवः गुणिभिः प्रसीदति प्रसीदति अस्तु अग्रे रामः गुणिनां श्रेष्ठः रामः गुणिनां श्रेष्ठः साधु
सम्बन्धाः गुणीन् आश्रयन्ति। ते सम्बन्धाः आश्रयन्ति किम् आश्रयन्ति? गुणीन् गुणीन् गुणिन् गुणीन् इति वा? गुणीन् गुणीन् गुणिम् इति वा? गुणीन् गुणीन् गुणिन् हा किन्तु गुणिन् इति रूपम् अस्ति वा अत्र? गुणिन् इति रूपं दृश्यते वा? हा कुत्र अस्ति गुणिन् इति रूपं? का विभक्तिः, किं वचनम्? गुणिनम् तत्र का विभक्तिः वक्तव्या? का विभक्तिः वक्तव्या भवत्याः मनसि? द्वितीया विभक्तिः वा? आं महोदय। द्वितीया विभक्तिरूपं किम् अस्ति? गुणिनं गुणिनौ गुणिनः। तर्हि अत्र गुणिनम् इति रूपम्। अवगतं वा? गुणिनम् इति रूपम्। तर्हि अत्र किञ्चित् परिवर्तयामि। गुणिनम् आश्रयन्ति। अस्तु, पञ्चमं वाक्यं। ये गुणीन् तुभ्यं नमः। हे गुणी तुभ्यं नमः। तत्र हे गुणी इति रूपम् अस्ति वा? एकवारं पश्यतु सम्बोधनरूपेषु। गुणिनः महोदय, गुणिनः। हे गुणिनः। गुणीन् गुणीन् एकवचनं वा? गुणिनः एकवचनं वा बहुवचनं वा? एकवचनं। तर्हि हे गुणिन् इति हे गुणिन् इति रूपम् अत्र दृश्यते वा? हे गुणिन् इति रूपम्। हे गुणि इति न, हे गुणिन् इति रूपम्। हे गुणिन् तुभ्यं नमः। इदानीं प्रश्नस्य अवकाशः अस्ति। सर्वे पञ्चवाक्यानि अवगतवन्तः वा? अन्यान् पृच्छामि। सत्यप्रेमा भगिनी उत्तमतया पञ्चवाक्यानि उक्तवती, किन्तु सर्वे एतानि पञ्चवाक्यानि अवगतवन्तः वा? Did you all understand the meaning of these 5 sentences? Anybody needs any help? द्वितीयम् अपि चत्वारि वाक्यं, द्वितीयं चतुर्थं वाक्यं किञ्चित् संशयः अवगतवती। अत्र गुणी इत्यस्य कः अर्थः? आदौ गुणीपदस्य कः अर्थः इति पश्यामः। गुणीपदस्य कः अर्थः? यः गुणवान्, गुणवान् इत्येव गुणी इति, गुणवान्। अस्य पदस्य कः अर्थः? यस्य गुणाः सन्ति सः गुणी, सः गुणी अथवा गुणवान्। गुणाः नाम किं? क्वालिटीस्, वर्च्यूस्। अत्र सद्गुणाः इत्येव अस्माभिः अवगन्तव्यं। सद्गुणाः, सद्गुणाः। यस्य सद्गुणाः सन्ति इत्युक्ते सत्यवचनं, परोपकारः, क्षमा, दया, एते सर्वे अपि सद्गुणाः। यस्य जनस्य सद्गुणाः सन्ति, यस्मिन् जने सद्गुणाः सन्ति सः गुणी इति गुणीपदस्य अर्थः। अत्र प्रातिपदिकं, प्रातिपदिकम् इत्युक्ते मूलरूपम् अस्ति गुणिन् इति। गुणिन् नकारान्तः पुल्लिङ्गशब्दः, नकारान्तः पुल्लिङ्गशब्दः, पुंलिङ्गशब्दः। प्रथमा एकवचनं रूपम् अस्ति गुणी इति। अस्तु, इदानीं द्वितीयं वाक्यं किम् अस्ति? देवः गुणिभिः प्रसीदति। देवः गुणिभिः प्रसीदति। प्रायः अत्र विवक्षितः अर्थः अस्ति
Deva or God is pleased with the virtuous people. Deva is pleased with virtuous people. Iti vivakshitah arthah. Vivakshitah arthana vaktum ishtah arthah. That is what she intends to say. Deva is pleased with virtuous people. Therefore, Satyaprema Bhagini has used here Tritiya Vibhakti. Gunina, Gunibhyam, Gunibihi. Atra drishyate kila Rupani. Gunina, Gunibhyam, Gunibihi. Tritiya Vibhakti Rupam. Gunina, Gunibhyam, Gunibihi. But in Sanskritam, we will not use the same Vibhakti which is used in our Prantiya Bhashasu or Pradeshika Bhashasu. To give this meaning, Deva is pleased with virtuous people. In Sanskritam, we have to use here Saptami Vibhakti. So we have to say here Gunishu Prasidati. This will be the correct way to tell this sentence. Devaha Gunishu Prasidati. Prasidati nama Santushyati, is happy iti artha. Satyaprema Bhagini atra kannada bhashayam ಅವರಿಂದ ಖುಷಿಯಾಗಿದ್ದಾರೆ ದೇವ್ರು ಅಂತ ಹೇಳ್ತೀವಲ್ವಾ, ಇದು ಕನ್ನಡದಲ್ಲಿ ಹೇಳಿ ಈ ವಾಕ್ಯನ. ಮಹೋದಯ, ನಾನಿದು ಬರ್ದಿಲ್ಲ. ನಾನು ಪ್ರತಿಭಾ ಭಗಿನಿಗೆ ಹೆಲ್ಪ್ ಕೇಳಿದೆ, ಅವರು ಹೇಳಿದ್ರು, ಅದ್ ಬರ್ದ್ಕೊಂಡು ಹೇಳಿದೆ ಮಹೋದಯ. ಏನ್ ಪರವಾಗಿಲ್ಲ, ಕನ್ನಡದಲ್ಲಿ ಇದೇ ವಾಕ್ಯವನ್ನು ಹೇಳಿ. ಅಷ್ಟು ಗೊತ್ತಾಗಲ್ಲ ಮಹೋದಯ ನನ್ಗೆ. ಇಲ್ಲ, ದೇವ್ರು ಖುಷಿ ಪಡ್ತಾರೆ. ಯಾರಿಂದ ಖುಷಿ ಪಡ್ತಾರೆ ದೇವ್ರು? ಒಳ್ಳೆಯವರಿಂದ ಖುಷಿ ಪಡ್ತಾರೆ. ಒಳ್ಳೆಯವರಿಂದ ಖುಷಿ ಪಡ್ತಾರೆ. ಹೌದು, ಹೇಳಿ ಇನ್ನೊಂದ್ಸಲಿ. ದೇವರು ಒಳ್ಳೆ ಮನುಷ್ಯ, ಒಳ್ಳೆ ಗುಣವಂತರ್ಗ ನೋಡಿ ಖುಷಿ ಪಡ್ತಾರೆ. ಅದೇ ಭಾವನ್ನ ಸಂಸ್ಕೃತದಲ್ಲಿ ಹೇಳ್ಬೇಕಾದ್ರೆ ತೃತೀಯ ವಿಭಕ್ತಿ ಬದಲು ಸಪ್ತಮಿ ವಿಭಕ್ತಿ ಪ್ರಯೋಗವನ್ನು ಮಾಡಬೇಕು ಅಂತ ನೀವಿಲ್ಲಿ ತಿಳ್ಕೋಬೇಕು ಅಷ್ಟೇ. ಸಪ್ತಮಿ ವಿಭಕ್ತಿ ಬಹುವಚನಂ ರೂಪಂ ಅಂದ್ರೆ ಇಲ್ಲಿ ನಮ್ಗೆ ಗುಣಿಷು ಅಂತ ಬರುತ್ತೆ. ಆವಾಗ ಈ ವಾಕ್ಯ ಶುದ್ಧವಾಗುತ್ತೆ. ಸಂಸ್ಕೃತದಲ್ಲಿ ಸಪ್ತಮಿ ವಿಭಕ್ತಿ ಪ್ರಯೋಗ ಮಾಡ್ಕೊಂಡ್ರೆ ಈ ಸಂದರ್ಭದಲ್ಲಿ ದೇವಃ ಗುಣಿಷು ಪ್ರಸೀದತಿ, ಆವಾಗ ಅದೇ ಅರ್ಥ ಬೋಧನೆ ಆಗುತ್ತೆ. ಓಕೆ, ಮೇಘನಾ ಭಗಿನಿ ಸ್ಪಷ್ಟಂ ವಾ? किमर्थं द्वितीया विभक्तेः नास्ति? किमर्थं सप्तमी विभक्ति? तत्र यं प्रति प्रीतिः अथवा आनन्दः अथवा स्नेहः अस्ति, तत्पदं सप्तम्यां भवेत्. एतदेव संस्कृतस्य भाषायाः शैली. इत्युक्ते सप्तमी विभक्तेः कः अर्थः? सप्तमी विभक्तेः अर्थः अस्ति अधिकरणं, बेस् इति. बेस् इति तर्हि तस्मिन् जने आनन्दः कस्य? देवस्य. अतः देवः गुणिषु प्रसीदति इति वाक्यप्रयोगः. अस्तु अस्तु, अवगतवती. पुनश्च चतुर्थं वाक्यम् अस्ति सर्वे सम्बन्धाः. सम्बन्धाः नाम रिलेशन्शिप्स्. अत्र कः अर्थः इत्युक्ते फ्रेंडशिप् इति वा भवतु अथवा फ्रेंडशिप् नेट्वर्क् इति अर्थः. सर्वे सम्बन्धाः गुणिनम् आश्रयन्ति. अहं किञ्चित् आश्रयन्ति. लोके यस्य सद्गुणाः अधिकाः सर्वे तेन जनेन एव सम्बन्धम् इच्छन्ति. अतः सर्वे सम्बन्धाः लोके ये भवन्ति, यदि कश्चन सद्गुणः अस्ति तेन सद्गुणयुक्तेन जनेन एव सर्वे सम्बन्धम् इच्छन्ति इति अत्र वाक्यस्य विवक्षितार्थः क्षम्यतां, विवक्षितार्थः. प्रायः लोकस्य व्यवहारः
विचारः किञ्चित् भिन्नम् अस्ति। सर्वे सम्बन्धाः अर्थम् आश्रयन्ति। यस्य जनस्य हस्ते अधिकं धनम् अस्ति सर्वे तेन धनिना सह सम्बन्धं कल्पयितुम् इच्छन्ति, किन्तु अत्र वाक्यदृष्ट्या एतत् साधुवाक्यमेव। गुणिनम् आश्रयन्ति। गुणिनं नाम गुणयुक्तजनं, गुणयुक्तजनम् आश्रयन्ति। के आश्रयन्ति? सम्बन्धाः आश्रयन्ति। अस्तु, अन्येषां संशयः वा किमपि प्रष्टव्यं वा? अस्तु, तर्हि अग्रे गच्छामः। अस्माकं क्रमानुसारम् अग्रे मेघना भगिन्याः अवसरः। गोशब्दः। गोशब्दः। अस्तु। गो ओकारान्त तत्र पुल्लिङ्गशब्दः। पुल्लिङ्गः। वाचयतु भगिनि। गौः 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 गौ साधु। गावौ गावः गां गावौ गाः गव गोभ्यां गोभिः गवे गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः गोः गवोः गवां गवी गवोः गोषु हे गौः हे गावौ हे गावः। दृष्ट्वा वदति वा अदृष्ट्वा वदति वा? दृष्ट्वा अपि वदितुं शक्यते। वक्तुं वदितुमपि साधु एव। वदितुमपि साधु, वदितुं शक्यते। अस्तु, इदानीं पञ्चवाक्यानि। गो शब्दस्य कः अर्थः? धेनुः इति स्त्रीलिङ्गं भवति, अत्र पुल्लिङ्गं। पुल्लिङ्गम् अस्ति। वृषभः। वृषभः कैटल इति। बाणः अपि अहं बाणः इति अर्थः अपि उपयुज्य अहं वाक्यं रचयामि। गोः तर्हि सर्वेषां कृते अस्तु, अहमेकवारं स्पष्टीकरोमि। गो शब्दस्य एतावन्तः अर्थाः सन्ति। गो इत्यस्य वृषभः, बाणः, इन्द्रस्य वज्रायुधं, जलं, सूर्यस्य किरणः, नेत्रं नाम नयनं, पशुः, गो इत्यस्य स्वर्गलोकः इत्यपि अर्थः अस्ति। वचनम् इत्युक्ते भाषणं, पुनश्च दिक् नाम डायरेक्शन। एकस्य एव गो शब्दस्य एते सर्वे अपि अर्थाः सन्ति। एतेषु वृषभार्थे, बाणार्थे, गव्यर्थे, इन्द्रस्य वज्रायुधार्थे, जलार्थे, किरणार्थे, नेत्रार्थे, पश्वर्थे, स्वर्गार्थे, वचनार्थे, दिगर्थे, एतेषु सर्वेषु अर्थेषु गो शब्दस्य प्रयोगः वैदिकवाङ्मये लोकवाङ्मये च दृश्यते. You have to remember that some shabdas in Sanskritam are used in many meanings. This is one such example. Shabdah ekah eva. Go is the just a shabda, but this shabda has been used in these many meanings in different both laukika vangmayam and vaidika vangmayam. So that's why based on the context we have to then decide what is the meaning of that particular padam. Okay, now when you tell a sentence, Meghana Bhagini, vakyam uktva asmin arthe go shabdasya prayogah kritah iti asman vadatu. Astu. Idanim vakyam. Atra गावः श्वः चरिष्यन्ति. अत्र गावः श्वः चरिष्यन्ति. साधु. अत्र गावः इत्यस्य
का विभक्तिः किं वचनं? प्रथमा विभक्तिः बहुवचनम्। अहं तदर्थं 1.3 इति लिखामि। 1.3 प्रथमा विभक्तिः बहुवचनम्। उत्तमम्। अत्र गावः श्वः चरिष्यन्ति। चरिष्यन्ति इत्यस्य कः अर्थः? आङ्ग्लभाषया वदतु। eat grass. ग्रेस् कुर्वन्ति। ग्रेस् कुर्वन्ति। अस्तु, उत्तमं। द्वितीयं वाक्यं। गौः काष्ठेन निर्मयति। गौः काष्ठेन निर्मयति। अत्र गौः काष्ठेन अहं निर्मयति इति भवती उक्तवती। अत्र कश्चन दोषः अस्ति, अतः अहं किञ्चित् परिवर्तनं करोमि। इदानीं तक्षकः इति एकं पदं योजयामि। तक्षकः इति पदस्य कः अर्थः? कार्पेण्टर् वा? तर्हि अत्र अहं किं करोमि? द्वितीया विभक्तिः एकवचनं रूपं प्रयुञ्जे। तर्हि तत्र किं भवति? गाम्। गाम् इति वा? आम्, गाम्। द्वितीया विभक्तिः एकवचनं। तक्षकः गां काष्ठेन निर्माति इति रूपं। निर्माति। निर्माति। निर्माति नाम टु मेक् इत्येव अर्थः किल? निर्माणं करोति। अत्र गाम् इति पदस्य कः अर्थः स्वीकृतः? बाणः। तर्हि तक्षक कार्पेंटर गाम् इत्युक्ते बाणं, एरो काष्ठेन निर्माति। यूजिंग वुड he makes the or he creates the bow इति अर्थः। साधु। तृतीयं वाक्यं। गोपालः गोपालः गाः अनयत्। अनयत्। गोपालः गाः अनयत्। अत्र गाः इति विभक्तिः वचनं किम्? द्वितीया विभक्ति बहुवचनं। द्वितीया विभक्तिः बहुवचनं। गोपालः गाः अनयत्। अनयत् इत्यस्य कः अर्थः? टु लीड्, लेड्। टु लीड्। अत्र भूतकालः। साधु, उत्तमं। भूतकालः। अग्रे चतुर्थं वाक्यं। गोषु इमौ गवौ अति सुन्दरौ स्तः। गोषु इमौ गवौ अति सुन्दरौ स्तः। अति सुन्दरौ स्तः। उत्तमं। तत्र गोषु इत्युक्ते अत्र का विभक्तिः? सप्तमी विभक्ति। सप्तमी विभक्ति बहुवचनं। अत्र गवौ इति गवौ द्वितीया विभक्ति द्विवचनम्। अत्र प्रथमा विभक्तिः द्विवचनं। यतोहि इमौ इमौ तर्हि तत्र शब्दरूपं सम्यक् वा? गावौ इति भवेत्, न तु गवौ। गवौ। गौः गावौ गावः। गावौ इति। गोषु इति शुद्धं गावौ। तर्हि अत्र गावौ इमौ गावौ अति सुन्दरौ स्तः। So the meaning of this sentence is, amongst the cows, amongst the bulls, these two bulls are beautiful. Iti asya vakyasya arthah. Ati sundarau, very beautiful. Okay, very good. Tarhi panchamam vakyam. गवे नमः। अत्र एकः संशयः अस्ति। यदि वयं चतुर्थी विभक्ति बहुवचनं रूपम् उपयुज्य वाक्यं
निर्माणं कृतवन्तः तर्हि किम् अस्ति नमः एव वा नमः एव यतोहि नमः इति अव्ययम् अस्ति अतः नमः इति पदस्य परिवर्तनं न भवति अतः एकवचने चतुर्थी विभक्तिः एकवचने गवे नमः एतदेव वाक्यं बहुवचनं रूपम् उपयुज्य वद गोभ्यः नमः गोभ्यः नमः अत्र कः अर्थः स्वीकृतः वृषभः इति वा आम् वृषभः इति अत्र अर्थः स्वीकृतः पूर्वतने वाक्ये अपि वृषभः इत्येव अर्थः now the floor is open for any questions any doubts by any other member of the group these 5 sentences are they clear to all of you friends any doubts anybody can please unmute and ask okay we will proceed tarhi krame agrimah avasarah asti sai krishnasya avasarah asti adau tatra shabdarupani vaktavyani वणिज् शब्दः जकारान्तः पुल्लिङ्गः वणिज् शब्दः जकारान्त पुल्लिङ्गः वणिज् वणिजौ वणिक् वणिजौ वणिजः वणिजं वणिजौ वणिजः वणिजा वणिग्भ्यां वणिग्भिः वणिजे वणिग्भ्यां वणिग्भ्यः वणिजः वणिग्भ्यां वणिग्भ्यः वणिजः वणिजौ वणिजौः वणिजां वणिजि वणिजोः वणिषु संबोधन रूपाणि हे वणिक् हे वणिजौ हे वणिजः वणिजोः इति उच्चारणं वणिजोः वणिक् इति शब्दस्य कः अर्थः मर्चेंट आपणिकः शॉपकीपर आपणः इति शॉप आपणिकः इति शॉपकीपर मर्चेंट बिजनेसमैन शॉपकीपर एते अर्थाः अत्र अस्माकं कोशे सन्ति मर्चेंट ट्रेडर इति प्रसिद्धः अर्थः अस्य शब्दस्य वणिक् आपणिकः साधु इदानीं वाक्यानि वक्तव्यानि साई कृष्ण वाक्यानि पूर्वमेव रचितानि वा अधुना भवान् वाक्यानि चिन्तयति वा नास्ति अहं रचितं मया रचितं अथवा अहं रचितवान् प्रथमं वाक्यं नगरे वणिजः सन्ति नगरे वणिजः वणिक् वणिजौ वणिजः सन्ति अत्र का विभक्तिः किं वचनं प्रथमा विभक्तिः बहुवचनम् in the city merchants are there good द्वितीयं वाक्यं अहं this statement itself I made a question and answer type little okay nagare ke vasanti vanijam के नगरे के वसन्ति वणिजः as द्वितीया विभक्ति बहुवचनम् I don't know if it counts as the second statement. अत्र द्वितीयं वाक्यं किं नगरे के वसन्ति इति प्रश्नः तदनन्तरं वणिजः अस्य प्रश्नस्य उत्तरं वा उत्तरं द्वितीया विभक्ति रूपं will it be नैव अस्य वाक्यस्य उत्तरम् अपि प्रथमा विभक्तिः बहुवचनमेव वणिजः वसन्ति इत्येव वणिजः वसन्ति इति okay
then I don't think that is a separate statement. Yes. अस्तु, चिन्ता नास्ति. अग्रे तृतीयं कृषकः वणिजा सह मित्रं स्थापयति. वणिजा सह मित्रं स्थापयति. मित्रं स्थापयति. What did you intend to convey? The farmer makes friendship with the merchant. अत्र किञ्चित् परिवर्तनं कुर्मः. वयं किं लिखामः इत्युक्ते कृषकः फार्मर् वणिजा सह with the merchant मैत्रीं करोति. फ्रेंडशिप इत्यस्य अर्थः मैत्री, मित्रम् इत्यस्य अर्थः फ्रेंड इत्येव. तो साधुवाक्यं किं भवति? कृषकः वणिजा सह मैत्रीं करोति. उत्तमं वाक्यं. मैत्रीं करोति. चतुर्थं वाक्यं एकवारं पश्यामि. वणिजां वस्तूनि either वणिजां वस्तूनि आपणिके सन्ति. आपणे सन्ति. The goods of the trader are there in the shop. Good. Vanijam vastuni आपणे सन्ति. Good. अत्र किम्? अत्र षष्ठी विभक्तिः बहुवचनम्. अत्र तु तृतीया विभक्तिः एकवचनं. साधु. अग्रे पंचमम् अन्तिमं वाक्यं. वणिजी गृहे धनम् अस्ति. अत्र परिष्कारः अपेक्षितः. वणिजः गृहे धनम् अस्ति. गृहे धनम् अस्ति. कस्य गृहे धनम् अस्ति? वणिजः गृहे धनम् अस्ति. षष्ठी विभक्तिः एकवचनं. वणिजः गृहे धनम् अस्ति. तर्हि सर्वैः एतानि पञ्चवाक्यानि अवगतानि वा? प्रश्नः अस्ति वा? संकोचं विना प्रश्नं कुर्वन्तु. भवन्तः प्रश्नं कुर्वन्ति चेदेव भवन्तः अवगन्तुं शक्नुवन्ति. अस्तु, अग्रे गच्छामः. अग्रिमः अवसरः अस्ति अपर्णा भगिनी. कः शब्दः? मरुत् शब्दः. सकारान्तः पुल्लिङ्गशब्दः. वदतु भगिनी. तकारान्तः पुल्लिङ्गः मरुत् शब्दः. मरुत् मरुतौ मरुतः. मरुतं मरुतौ मरुतः. मरुता मरुद्भ्यां मरुद्भिः. मरुते मरुद्भ्यां मरुद्भ्यः. मरुतः मरुद्भ्यां मरुद्भ्यः. मरुतः मरुतोः मरुतां. मरुति मरुतोः मरुत्सु. हे मरुत् हे मरुतौ हे मरुतः. कः अर्थः अस्य शब्दस्य? पवन मारुति पवन. एकस्मिन् अहं दृश्यामि शिवस्य शिवनाम अपि मरुतः अस्ति. अत्र
वयं किम् अर्थं स्वीकुर्मः इत्युक्ते एर् इति अर्थः मरुत् वायुः अथवा वायुदेवः अपि वायुः इति भूतमस्ति पञ्चभूतेषु अन्यतमं वायुः अस्ति वायुभूतस्य देवः वायुदेवः अपि मरुत् इत्येव अस्तु इदानीं पञ्चवाक्यानि प्रयत्नं करोतु उत्तमं महोदय सर्व मरुत्तः शब्दः गृहीतवान् दोषं चेत् हेल्प्स् पाठः किमर्थं क्रियते पाठः किमर्थं क्रियते अभ्यासार्थमेव अतः दोषविषये सङ्कोचः मास्तु निस्सङ्कोचं सर्वत्र मरुतः अस्ति सर्वत्र मरुतः अस्ति इदानीं मरुतः का विभक्तिः किं वचनम् अहं प्रथमा विभक्ति बहुवचनं सन्ति प्रथमा विभक्तिः बहुवचनं तर्हि अत्र अस्ति इति साधुरूपं वा बहुवचने अस्ति किल मरुतः तर्हि अत्र किं भवतु क्षमिಸಿ भवताम् ಇದು नेट्वर्क् ಪ್ರಾಬ್ಲಮ್ ಆಯಿತು पुनरेकवारं वदामि प्रथमा विभक्ति मरुतः मरुतः इति प्रथमा विभक्तिः बहुवचनं सम्यक् उक्तं भवत्या अत्र बहुवचनम् अस्ति तर्हि क्रियापदमपि बहुवचने भवतु सन्ति सन्ति भवेत् सर्वत्र मरुतः सन्ति इति वाक्यम् अस्तु उत्तमम् अग्रे मरुते नमः मरुते नमः साधुवाक्यम् रामस्य भक्तः मरुतः अहम् इदानीं रामस्य भक्तः किं पदं मरुतः मरुतः तत्पूर्वं मरुते नमः अत्र का विभक्तिः किं वचनं चतुर्थी विभक्ति वचनं प्रथमवचनम् एकवचनम् इति वक्तव्यम् एकवचनं रामस्य भक्तः मरुतः अत्र का विभक्तिः षष्ठी विभक्ति विभक्तिः षष्ठी प्रथमा एकवचनं विभक्तिः एकवचनम् इति भवती वदति अत्र दोषः अस्ति अतः किञ्चित् परिष्कारं कुर्मः तर्हि अत्र किं भवेत् रामस्य भक्तः मरुत् अस्ति अत्र किं भवति प्रथमा विभक्तिः एकवचनं रामस्य भक्तः वायुदेवः अस्ति रामस्य भक्तः मरुत् अस्ति अतः अत्र प्रथमा विभक्तिः एकवचनं रूपं प्रयोक्तव्यम् दोषः कः इत्यपि स्पष्टं किल Did you understand your mistake? Yes. That is also important. Okay, very good. अग्रे तृतीयं वाक्यम् अद्य शीतलं मरुतं प्रवहति अद्य शीतलं मरुतं प्रवहति द्वितीया एकवचनम् ओके अत्रापि किञ्चित् परिष्कारः अपेक्षितः मरुत् शब्दस्य किं लिङ्गं पुल्लिङ्गम् अस्ति तर्हि अत्र प्रवहति इति अस्ति प्रवहति इति क्रियापदम् अस्ति प्रवहति उत्तमं क्रियापदं साधु क्रियापदं फ्लोस् इति अर्थः तर्हि अत्र मध्ये अद्य शीतलः मरुत् प्रवहति स्मरति वा विशेषस्य यल्लिङ्गं forgot
विशेष्यस्य यत् लिङ्गं या च विभक्तिः यच्च वचनं विशेषणस्य अपि तद्लिङ्गं सा च विभक्तिः तद्वचनम्। अत्र मरुत् इति पुल्लिङ्गशब्दः, अतः विशेषणं शीतलशब्दस्यापि पुल्लिङ्गरूपस्य प्रयोगः कर्तव्यः। अद्य शीतलः मरुत् प्रवहति। पुनः अत्र एकवचन प्रथमा विभक्ति प्रयोगः, यतोहि कर्ता मरुत् एव अस्ति, द्वितीया विभक्तेः आवश्यकता नास्ति। अस्तु, इदानीं पञ्चमं वाक्यं। पञ्चमवाक्यं प्रातः मरुतः शुद्धः भवति। प्रातः मरुतः शुद्धः भवति। शुद्धः प्रातः मरुतः शुद्धः भवति। अत्र मरुतः इति का विभक्तिः, किं वचनम्? प्रथमा बहुवचनं। I could only get only for प्रथमा। चिन्ता नास्ति। तर्हि शुद्धः इत्यपि प्रथमा विभक्ति बहुवचनं भवतु किल? शुद्धः शुद्धाः भवति। शुद्धाः क्रियापदमपि बहुवचने भवतु किल? प्रातः मरुतः शुद्धाः भवन्ति। अवगतं वा? अवगच्छामि। मरुतः इति बहुवचने अस्ति, तर्हि विशेषणपदं शुद्धः अपि बहुवचने भवतु, क्रियापदमपि बहुवचने भवतु। प्रातः मरुतः शुद्धाः भवन्ति। उत्तमं, सम्यक् अभ्यासः कृतः, आनन्दः। अग्रे कस्य अवसरः अस्ति? सीमा भगिनी। महोदय, एतत् प्रश्नः पृच्छतु भगिनी। अत्र पञ्चम उदाहरण वाक्यः अस्ति किल, अतः मरुतः इति अस्ति। मरुतः कथं बहुवचनं भवति? वायुदेवः किल? अत्र कथम् इति वा? अत्र मरुत् इति शब्दः अस्य वायुः इति एकः अर्थः अस्ति। आङ्ग्लभाषायां वदामः किल, द विण्ड्स् आर् ब्लोयिङ्ग्, विण्ड्स् आर् ब्लोयिङ्ग् इत्युक्ते कः अर्थः? वारं वारं वायुप्रवाहः भवति। द विण्ड्स् आर् ब्लोयिङ्ग् इति अर्थः। विण्ड्स् इत्यपि अस्ति। देवस्य विषये नास्ति, किन्तु विण्ड् इति अर्थः। धन्यवादः, अवगतं महोदय। साधु। अधुना कस्य अवसरः अस्ति? सीमा भगिन्याः। कः शब्दः सीमा भगिनी? पचत् शब्दः अस्ति। अस्तु, पचत् अस्ति वा? अत्र तकारान्त नपुंसकलिङ्ग, तकारान्त पुल्लिङ्ग शब्दः, किन्तु अस्मिन् जालस्थाने पचन् शब्दः नास्ति। भवन्तः पुस्तके पश्यन्तु। अस्तु, भवती वदतु शब्दरूपाणि। पचत् शब्दः तकारान्तः पुल्लिङ्ग शब्दः पचत्। पचन् पचन्तो पचन्तः शब्दः किल? एकनिमिषं, कः प्रश्नः? एतत् पचत् शब्दः तकारान्त नपुंसकलिङ्गः भवति वा महोदय? अग्रे वदतु भगिनी, सीमा भगिनी। किं भगिनी न श्रुतं, पुनरेकवारं वदति वा? एतत् नपुंसकलिङ्गः किल इति पृष्टवती। पुल्लिङ्ग इति उक्तवन्तौ। नैव पुल्लिङ्गमेव। अत्र अस्य उत्तरं वदामि। सीमा भगिन्याः अवसरात् परम् अहं भवत्याः उत्तरम् अहं स्पष्टीकरिष्यामि, किं लिङ्गम् इति। सीमा भगिनी वदतु शब्दरूपाणि। पचन् तकारान्तः पुल्लिङ्गः शब्दः पचत्। पचन् पचन्तो पचन्तः। हे पचन् हे पचन्तो हे पचन्तः। पचन्तं
पचन्तौ पचतः पचता पचद्भ्यां पचद्भिः पचते पचद्भ्यां पचद्भ्यः पचतः पचद्भ्यां पचद्भ्यः पचतः पचतोः पचतां पचति पचतोः पचस्तु साधु स्पष्टम् उच्चारणम् इदानीं कः अर्थः पचन् इति पदस्य कः अर्थः पचन् अर्थः कुक् or ripen sun fire अस्ति अत्र किम् अस्ति इत्युक्ते अत्र पच् इति धातुः पच् धातुः पुनश्च कश्चन प्रत्ययः अस्ति शत्रुप्रत्ययः अस्ति अस्य अर्थः अस्ति it refers to a person who is currently cooking, a person who is involved in cooking इति अस्य पदस्य अर्थः पचति पचतः पचन्ति you have heard of that kriya padam so pachan for example I will tell a very simple sentence then we'll understand the meaning of this word pachan aham pachan दूरवाणी यंत्रम पश्यामि so the meaning of this sentence is while cooking I am watching the mobile phone is the meaning of this sentence. So pachan refers to a presently ongoing action, but it refers to the person who is presently doing the action of cooking. So when we are doing two actions simultaneously, so like that, one more example I'll give you. Aham gachan Rama nama smaranam karomi. Means what? While walking or while going, I remember the name of Rama. So in both these places, it is a singular form. Gachan, pachan, like that. Yeah. Anyway, we will see the sentences. Did all of you understand this? Mahodaya. Tarihi idanim panchavakyani Seema Bhagini. Whatever you have written, you tell. We will do the corrections. Okay. Actually, I have done it on the basis of Shabda. Request others to be on mute. I am not able to hear Seema Bhagini. Request others to be on mute. Seema Bhagini, can you repeat, please? I have written based on Pachat Shabda, certain sentences, question, and certain words. Simple are there. I have not done very big. I could not understand how to make it, but I tried. Right. Tell. Ka pachati. Okay. Question asti. Prashnah asti. Idani uttarah Seema pachati. We will make some small change, okay? So that we will be able to use. So pachati is a kriya padam. It is not a shabda. What you have now read out is the pachan shabda. So we'll make a small change. Instead of ka, I'm going to write kaha. Okay? And I'll write kaha pachan. Can you tell me any other kriya padam? Kaha pachan. Seema odanam. No, see, so instead of I'm not getting this. Actually, I'm not getting this. No problem. I'm helping you. Kaha pachan likhati. What could be the meaning of this sentence? Kaha pachan likhati. What is she writing while cooking? No. Kaha is who. Who is writing while cooking? Okay. Okay. Now I changed it from
feminine gender to male gender because the shabda that you have practiced is pullinga shabda. Okay. Yeah. So I will change the answer also. So I will change the answer. Okay. Manoharaha, somebody's name. Manoharaha Pachan Likati. The answer is Manoharaha Pachan Likati. So Manohar is writing while cooking. Okay. Okay. No Honestly, I was not able to make sentences based on this. I'm so sorry. I tried, but I couldn't get, and all have gone under the Pachati wala stuff. So I think I've gone all wrong in this. I will convert it into the way that I would have that okay. It is correct. So don't worry. You tell the sentence whatever you have written. Okay. Seema kutraha pachati. Seema pakashalayam pachati. So I said Seema like I've all done. Seema putraha pakashalayam pachati. Okay, now I'm going to make a small change. Instead of the now I'll list Seema putraha pakashalayam pachan mitrena saha sambhashanam karoti. Mitrena saha sambhashanam karoti. Now you tell the meaning of this sentence. Seema's son, while cooking, Seema's son was conversing with his friend. Excellent. So while cooking, that is the magic of this word called pachan. Seema's son, while cooking, is talking to his friend. Excellent. Very good. One more sentence. I did some typing mistake. I'll correct it here. Mitrena saha. You proceed. Yeah. Okay. Balakaha. Balakaha. I'm just trying to make some changes. Just give me a second. Balakaha. Balakaha. Amba saha. Pachan vartate. Excellent. Balakaha ambaya saha pachan vartate. Here also prathama vibhakti hi ekavachan. What is the meaning of this sentence? Means while cooking with his mother, he is talking to her. Vartate means just to be present. Okay, vartate. Sorry. Vartate. Present. Sorry. So, boy becomes is talking. Boy is present with his mother while cooking. Balakaha ambaya saha pachan vartate. Ambaya saha. Ambaya iti tritiya vibhakti ekavachanam. Ambaya saha. Very good. Your fourth and one more sentence. Last sentence. Okay, I'm going to give you the word. You have to complete. Okay. Let's make this thing. Okay. Mata. I'm going to put a blank here. You have to fill the blank. Okay. Putram we will say. Putram pashyati. Okay. Now from the Pachan Shabda table, you have to fill this blank. Mata dash putram pashyati. Mata. Putram is which vibhakti and which vachanam? Putra is pullinga shabda. Putraha, putre, putraha, putrau, putraha, putram, putrau, putran, like Rama shabda. Yeah. Anybody else wants to attempt? What could be the right form of pachat dhatu, pachat shabda that we have to fill here? Pachantam. Very good. Who answered this? Pratibha Bhagini. Radhika Bhagini. So the correct answer here is Vidya Vibhakti hi Ekavachanam. Seema Bhagini, can you guess the meaning of this sentence?
No, I'm not able to. Let me help you. Mother is seeing the boy who is cooking. Oh, okay. Boy while he is cooking. Seeing the boy while he is cooking. See, I am not so good in English. You can correct me in my English, but I find it difficult sometimes to translate exactly in English. Basically, the boy is the son is cooking, and mother is seeing the son cooking. Okay. Mother is watching the son while he's cooking. Mother is watching while the son is cooking. Mother is watching while the son is cooking. While the son is cooking. This will be the correct English sentence. Mama Angla bhasha prayoge dosha. Instead of the son, we can say her son is cooking. एतदपि वक्तव्यं महोदय. Mother watches cooking son. That Seema Bhagini will tell us that English is wrong there. Mother is watching while her son is cooking. Or we can say in simple present, mother watches her son cooking. Mother watches her son cooking. This is also correct. Yes. Okay, mother watches her son cooking. Basically, son is involved in cooking action, and while he is cooking, mother is watching him. Okay. तर्हि अत्र समयः अस्माकं सीतः अहं जानामि सर्वेषाम् अवकाशः न आगतः इति शरत् महोदयस्य प्रतिभा भगिन्याः राधिका भगिन्याः च अग्रिम पाठे वयं भवतां वाक्यानि परिशीलयिष्यामः. चिन्ता मास्तु. अहं शान्तिमन्त्रम् उक्त्वा रेकार्डिङ्ग् स्थगयामि. तदनन्तरं यदि प्रश्नाः सन्ति चेत् अहं किञ्चित् वार्तालापं कर्तुम् इच्छामि. महोदय शान्तिमन्त्रम् उक्त्वा अहं रेकार्डिङ्ग् स्टाप् करोमि. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः.